आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम्
अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं
जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं
सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम् आदित्यहृदयाय पुण्यं सर्वशत्रुविनाशनं जयवाहं जपे नित्यम् अक्षयं परमं शिवम्